ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु मत्वर्थीयप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं पठितम् अनुकाभिकाभिकः कमिता। कमिता इत्यस्मिन् अर्थे अनुक अभिक आभिक इति एतत् शब्दत्रयं कन् प्रत्ययान्तं निपात्यते। अनुकामयते, अनुकः अभिकामयते, अभिकः अभीकः इत्यादिरीत्या त्रीणि रूपाणि तत्र दृष्टानि। ततः अग्रे सूत्रम् अस्माभिः पठितं पार्श्वेनान्विच्छति इति। तत्र पार्श्व इत्यस्मात् शब्दात् अन्विच्छति इत्यस्मिन् अर्थे कन् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। तत्र उक्तम् अनृजुः उपायः यः भवति सः उपायः पार्श्वम् इत्युच्यते। तेन अन्विच्छति इति पार्श्वकः भवति इति तत्र रूपं साधितं, नाम पार्श्वकः इति रूपं साधितं। ततः परम् अयश्शूलदण्डाजनाभ्यां ठक्ठयुम् इति सूत्रं तत्र पठितं। तत्र अयश्शूल दण्डाजन इति आभ्यां यथाक्रमं यथासङ्ख्यं ठक्ठयुम् इति प्रत्ययौ भवतः। तीक्ष्णः उपायः अयश्शूलं तेन अन्विच्छति, नाम अन्विच्छति इत्यस्मिन् अर्थे एव तेन अन्विच्छति इति आयश्शूलिकः इति उदाह्रियते। अपि च दण्डाजनं दम्भः, नाम दण्डाजनं दम्भः भवति, तेन अन्विच्छति इति दाण्डाजिनिकः इति भवति। आयश्शूलिकः साहसिकः दाण्डाजिनिकः इति। दाण्डाजिनिकः धूर्तः भवितुम् अर्हति, साहसिकः अपि भवितुम् अर्हति। समीचीनं। तदनन्तरं तावतिथं ग्रहणमिति लुग्वा इति सूत्रम् अस्माभिः अग्रे पठितं। तत्र तृतीयान्तात् पूर्णप्रत्ययान्तात् ग्रहणम् इत्यर्थे कन् स्यात्, पूर्णप्रत्ययस्य च लुग् विकल्पेन भवति इति तस्य अर्थः दृष्टः। द्वितीयकं द्विकम् इति उदाहरणद्वयं तत्र दृष्टं। द्वितीयकं द्विकं वा ग्रहणं देवदत्तस्य इति, अर्थात् द्वितीयेन रूपेण ग्रहणम् इति अर्थः तत्र मूले एव स्पष्टीकृतः। ततः परं तावतिथेन गृह्णाति इति कन् वक्तव्यो नित्यञ्च लुगु इति वार्तिकं किञ्चन अस्माभिः पठितं। तत्र नाम प्रकृते कन् इति प्रत्ययः भवति, पूर्णार्थकप्रत्ययस्य च नित्यतया लुक् भवति। षष्ठेन रूपेण गृह्णाति, षट्को देवदत्तः। पञ्चमेन रूपेण गृह्णाति, पञ्चको देवदत्तः इति प्रकृते कर्तृर्थे अत्र कन् भवति, पूर्वं तु ग्रहणार्थे कन् कृतः इति भेदः अपि तत्र दृष्टः अस्माभिः। तदनन्तरं स एषां ग्रामणीः इति सूत्रं पठितं। ग्रामणीविशेषवाचकात् शब्दात् प्रथमान्तात् अस्य इत्यस्मिन् अर्थे कन् भवति इति तस्य अर्थः दृष्टः। समीचीनं। ततः देवदत्तः तत्र उदाहृतं, नाम देवदत्तः मुख्यः येषाम् इति देवदत्तकाः, ग्रामणीशब्दः तत्र मुख्यार्थे गृहीतः। त्वं मुख्यः येषां त्वत्काः, ते त्वत्काः, अहं मुख्यः येषां ते मत्काः, एवं रीत्या कन् प्रत्ययान्ताः विशिष्टाः प्रयोगाः एते दृष्टाः। ततः शृङ्खलमस्य बन्धनं करभे इति सूत्रं पठितं। तत्र सूत्रस्य अर्थः दृष्टः यत् करभस्य शृङ्खलम्, अस्य करभस्य शृङ्खलम् अर्थात् बन्धनम् इति विग्रहे
बन्धनविशेषणात् शृङ्खल इति शब्दात् प्रथमान्तात् अस्य करभस्य इत्यर्थे कन् प्रत्ययः भवति इति अर्थः दृष्टः। शृङ्खलं बन्धनम् अस्य इति शृङ्खलकः करभः इति उदाहरणं तत्र साधितं। ततः परं सूत्रं पठितम् उद्ग उन्मनाः इति। तस्य अर्थः उक्तः उद्गतमनस्कवृत्तेः उच्छब्दात् स्वार्थे कन् प्रत्ययः भवति इति। उत्कः इति प्रयोगः तत्र साधितः, अर्थात् उत्कण्ठितः इति। उद् इत्यस्मात् अत्र स्वार्थिकः कन् प्रत्ययः निपातितः उन्मनाः इत्यस्मिन् अर्थे। ततः कालप्रयोजनात् द्रोगे इति सूत्रम् अस्माभिः पठितम्। तत्र कालवचनात् प्रयोजनवचनात् च कन् स्यात् द्रोगे इति अर्थः तस्य सूत्रस्य दृष्टः। द्वितीये अहनि भवः द्वितीयको ज्वरः इति कालवचनात् कनः उदाहरणं दृष्टं। प्रयोजनं कारणं रोगस्य फलं वा इति तत्र प्रयोजनशब्दस्यापि अत्र सान्दर्भिकः अर्थः उक्तः। अतः तत्र प्रयोजनपक्षे उदाहृतं विषपुष्पैः जनितः विषपुष्पकः ज्वरः रोगस्य कारणम् अथवा फलम् इति खलु उक्तम्। उष्णं कार्यम् अस्य इति उष्णकः इति तत्र पठितं। ततः तत्र प्रत्युदाहरणमपि अस्माभिः दृष्टं। रोगे किं द्वितीयो दिवसः अस्य इति एवं खलु। नाम प्रकृते रोगार्थः न गम्यते, अतः द्वितीय इत्यस्मात् शब्दात् कन्नपि न भवति। अस्य अयं द्वितीयः दिवसः वर्तते। अस्य शिशोः वा अथवा कस्यचित् जनस्य कार्यविशेषे अथवा कस्यचित् वस्तुनः पदार्थस्य वा अस्तित्वे अथवा कार्यविशेषे तत्र द्वितीयम् इदं दिनं वर्तते। अतः तत्र रोगार्थः नास्ति इति कृत्वा कन् न भवति। द्वितीयः इति तावदेव, तथैव तिष्ठति तावदेव। ततः अस्माभिः सूत्रं पठितं तदस्मिन्नन्नं प्राये संज्ञायाम् इति। तस्य अर्थः दृष्टः। प्रथमान्तात् सप्तम्यर्थे कन् स्यात् यत् प्रथमान्तम् अन्नं चेत् प्रायविषयं तत् इति। तस्य उदाहरणं दृष्टं। गुडापूपाः प्रायेण अन्नं नाम खाद्यं यस्यां पौर्णमास्यां सा एषा पौर्णमासी गुडापूपिका पौर्णमासी भवति इति तत्र उदाहरणमिदम् अस्माभिः साधितम्। सूत्रगतमिदम् उदाहरणं सिद्धम्। एतावानेव च विषयः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। नाम सूत्रार्थः एव आसीत्। प्रथमान्तात् अन्नवाचकात् अस्मिन् इत्यर्थे कन् स्यात् अन्नस्य बाहुल्ये गम्ये संज्ञायाम् इति तत्र अर्थः दृष्टः, सूत्रस्य उदाहरणं च साधितम् इति एतावान् विषयः गतपाठे पठितः। अयं च तद्धितेषु मत्वर्थीयप्रकरणस्य षष्ठः पाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् तत्र मत्वर्थीयप्रकरणस्य अस्य सप्तमः पाठः अस्माकं क्रमे आरब्धः भवति। समीचीनं। तत्र अग्रे वार्तिकं वर्तते इत्थं वटकेभ्य इनिर्वाच्यः इति। वटकेभ्यः इति पञ्चमी विभक्ति भवति, पञ्चम्यन्तं भवति, पञ्चमी बहुवचनान्तं भवति। इनिः इति प्रथमान्तं भवति, वाच्यः इत्यपि प्रथमान्तं भवति। समीचीनं। तत्र वार्तिकस्य कः अर्थः इति चेत्
नाम वटक इति शब्दादपि नाम तत्र कन् तत्र इनि प्रत्ययः वक्तव्यः। कनः अयम् अपवादः भवति अयम् इनि संज्ञायामेव नाम संज्ञायां गम्यमानायां तर्हि तत्र वटकिनी इति उच्यते। अग्रे कथयति वटकाः प्रायेण अन्नम् अस्याम् एवं किल पौर्णमास्यां नाम अस्यां पौर्णमास्यां सा एषा पौर्णमासी वटकिनी भवति इति। वटकम् अपि खाद्यविशेषः कश्चन भवति। तत्र आधुनिकभाषायां दक्षिणभारते वडा इति वदन्ति, इड्लि वडा इति, तस्य वटकम् इति नाम। अतः एषा पौर्णमासी वटकिनी पौर्णमासी वर्तते। समीचीनम् इति एतावान् विशेषः अस्मिन् वार्तिके वर्तते। इदानीम् अग्रिमं सूत्रं पश्यामः। सूत्रम् अग्रे वर्तते कुल्माषादैन् इति। तत्र कुल्माषात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। द्वितीयम् ऐ इति पदं भवति। प्रकृते तदस्मिन्नन्नं प्राये संज्ञायाम् इति सूत्रम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतच्च सर्वम् अनुवर्तते। व्याख्याता कथयति कनोपवादः नाम एषः कनः अपवादः वर्तते। तत्र कुल्माषशब्दस्य अर्थं कथयति स्याद्यावकस्तु कुल्माषः चणको हरिमन्थकः इत्यमरः। नाम खाद्यविशेषेषु अथवा धान्यविशेषेषु एव तत्र कुल्माषशब्दः परिगणितः वर्तते। कुलुत्थ इत्यपि नामान्तरं भवति अस्य कुल्माष इत्यस्य। समीचीनं। तर्हि सूत्रस्य अर्थः कः इति चेत् कुल्माष इत्यस्मात् शब्दात् प्रथमान्तात् सप्तम्यर्थे ऐ इति प्रत्ययः भवति। ऐ प्रत्यये कृते सति संज्ञा यदि गम्यमाना भवति तर्हि समीचीनं। तत्र उदाहृतं मूले पश्यन्तु कुल्माषाः प्रायेण अन्नम् अस्याम् इति कौल्माषी एवं खलु अन्नं नाम भक्ष्यं खाद्यम्। इति नाम सा एषा पौर्णमासी कौल्माषी इति भवति। कुल्माष इति शब्दात् ऐ प्रत्ययः भवति। कुल्माष ऐ आदिवृद्धिः कौल्माष अ षकारोत्तरवर्ती यः अकारः अस्ति तस्य लोपः अत्र भवति। कौल्माष इति सिद्ध्यति स्त्रियां। तत्र टिड्ढाणैन्द्वयसजित्यनेन इत्यादिना ङि प्रत्ययः भवति कौल्माष इ पुनः भत्वात् अलोपः कौल्माष इ कौल्माषि। ततः सुप्रत्ययः तस्य च हल्यादिना लोपः भवति। कौल्माषि इति रूपं सिद्धं भवति। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयं तत्र अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति श्रोत्रियंश्छन्दोधीते इति। समीचीनं। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं भवति श्रोत्रियन् इति, प्रथमान्तं च इदं पदं भवति। द्वितीयं भवति छन्दः, इदं द्वितीयाविभक्तेः एकवचनान्तं भवति। तृतीयं पदं भवति अधीते। अधीतेति अधि उपसर्गपूर्वक इङ् अध्ययने इति धातोः लट्लकारे प्रथमपुरुषे एकवचने क्रियापदं भवति। एकवचनस्य क्रियापदं भवति। तत्र सूत्रस्य अर्थः उच्यते।
किं कथयति चेत् व्याख्यातारं पश्यन्तु। आम्, अपि च अत्र किं किम् अनुवर्तते तदपि द्रष्टव्यं। तदेव प्रकृते तद्धिताः इति अधिकारः वर्तते एव। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकं सर्वं वर्तते। वस्तुतः निपातनमिदं वर्तते, अतः प्रत्ययः परश्च इत्यादिनां तथा अधिकाराणामत्र प्रयोजनं नास्ति, परन्तु अग्रेपि तेषाम् अनुवर्तनं भवति, अतः अत्रापि तेषां सम्बन्धः तु भवत्येव, नाम अनुवृत्तिविच्छेदः यथा न स्यात् तदर्थम्। कथयति द्वितीयान्तात् छन्दश्शब्दात्। कः शब्दः? छन्दस् इति नपुंसकलिङ्गे च यः भवति, तस्मात् द्वितीयान्तात् अधीते इत्यर्थे घन्, एवं किल। छन्दस् इत्यस्मात् शब्दात् अधीते इत्यस्मिन् अर्थे घन् इति प्रत्ययः भवति। प्रकृतेः श्रोत्रादेशश्च निपात्यते इति। प्रकृतिः नाम प्रकृतिः का? छन्दस् इति प्रकृतिः, तस्याः स्थाने श्रोत्र इति अकारान्तः आदेशः अपि निपात्यते। कथयति अध्येत्रणोपवादः इति, नाम अयम् अध्येत्रण यः वर्तते तदधीते तद्वेद इत्यनेन यः विधीयते तस्य एषः अपवादः भवति इति। समीचीनम्। एवं किल। ततः उदाह्रियते, मूले पश्यन्तु, श्रोत्रियः, एवं खलु। तर्हि छन्दसशब्दात् तदधीते तद्वेद इत्यस्मिन् अर्थे छन्दस् इति द्वितीयान्तात् घप् प्रत्ययः, तस्य स्थाने इयादेशः, श्रोत्र इय इत्यवस्थायां नैव, आदौ तु छन्दस् एव भवति, एतेनैव सूत्रेण निपातनवशात् छन्दस् इत्यस्य स्थाने श्रोत्र इति आदेशः, तदनन्तरं श्रोत्र इय इति स्थितिः लभ्यते। आयने ईनियः इत्यादिना तत्र घः स्थाने इयादेशः भवति, ततः श्रोत्र इत्यस्य स्थाने नैव, छन्दस् इत्यस्य स्थाने श्रोत्र इति आदेशः भवति, ईय इति यदा परतः भवति तदा अकारस्य लोपः भवति, यस्य इति चैत्यनेन श्रोत्रिय इति रूपं सिद्धं भवति, ततः सुप्रत्ययः सस्य रुत्वे विसर्गे सति श्रोत्रियः इति प्रयोगः तत्र सिद्धः भवति। एवं खलु। ततः अग्रे तत्र उच्यते वा इत्यनुवृत्तेः छन्दसः, एवं खलु। कथयति अग्रे तावतिथमिति सूत्रात् मण्डूकप्लुत्या इति शेषः। वा इति अनुवृत्तेः छन्दसः, वा इति विकल्पस्य अनुवर्तनमत्र स्वीक्रियते। कथयति ततश्च घनभावे अध्येत्रण इति भावः। मूले उक्तं खलु, नाम वा इति अनुवर्तते, अतः कृत्वा विकल्पेन एषा व्यवस्था भवति, नाम पक्षे छान्दसः इत्यपि प्रयोगः भवति। छन्दसशब्दात् अत्र अध्येत्रण एव भवति, तदधीते तद्वेद इत्यनेन अणप्रत्ययः भवति, यश्च अस्माभिः पूर्वं पठितः। समीचीनं। तथा छन्दस अण इत्यवस्थायाम् आदिवृत्तिः भवति, छान्दस् छान्दसः सुप्रत्ययः सस्य ऋत्वविसर्गे सति छान्दसः इति प्रयोगः तत्र सिद्धः भवति। समीचीनं। तदेव व्याख्यात्र उक्तं ततश्च घनभावे अध्येत्रण इति भावः। अग्रे कथयति वाग्रहण अननुवृत्तौ तु, नाम वा इत्यस्य अनुवृत्तिः यदि न स्यात् तर्हि तु घना अध्येत्रणः बाधः, घन् यः वर्तते तेन अध्येत्रण यः अस्माभिः पूर्वं पठितं तस्य पूर्वं यः पठितः तस्य बाधः एव स्यात् इति बोध्यं। नाम एवं रीत्या अत्र ज्ञातव्यं। तेन तु तत्र श्रोत्रियः इति एक एव प्रयोगः स्यात्, पक्षे तत्र छान्दसः
इति च प्रयोगः न स्यात् इति एतदर्थं तत्र वा इत्यस्य ग्रहणस्य वा इत्यस्य अनुवर्तनम् अत्रापि भवति इति भावः। एवं किल सा च अनुवृत्तिः तावतिथमिति तावतिथं ग्रहणमिति लुग्वा इत्यस्मात् सः वा अत्र अनुवर्तते इति भावः। मण्डूकप्लुत्या अनुवर्तते, यतः मध्ये अन्यानि अपि सूत्राणि वर्तन्ते, अतः परन्तु अनुवर्तनं तु तस्मादेव वा इत्यस्य भवति, न मण्डूकप्लुत्या भवति। मध्ये च वा इति नापि पठितमस्ति। ततः अस्मिन् सूत्रे एतावानेव विशेषः श्रोत्रियश्छन्दोऽधीते इत्यत्र। इदं सूत्रमपि सम्यक्तया स्मर्तव्यं, यतोहि तत्र उत्तरार्धस्य यदा आरम्भः भवति तर्हि तत्र मङ्गलाचरणं यत् क्रियते तस्य आरम्भे एव एषः शब्दः उपयुज्यते। कः? श्रोत्रियः। तत्र उच्यते श्रोत्रियः, तत्र श्रौत्रार्हन्ति चणैर्वण्णैर्महर्षिविरहर्दिवं तौष्टूयमानोऽप्यगुणो विभृविजयतेतरां। श्रोत्रिय इति नोपयुज्यते, श्रौत्र इति उपयुज्यते। तस्य च सिद्धिः श्रोत्रियशब्दादेव भवति। तत्र श्रोत्रिय इति शब्दः कथं सिद्ध्यति इति अस्माकं बुद्धौ स्यात्। सम्यक्। ततश्च अग्रे सूत्रं वर्तते, श्राद्धमनेन भुक्तमिनिठनौ इत्यस्ति। सूत्रे प्रथमं पदं भवति श्राद्धं, प्रथमान्तमिदं पदं भवति, प्रथमाविभक्तेः एकवचनं। द्वितीयं पदं भवति अनेन, अनेन इति तृतीयान्तं, तृतीयाविभक्तेः एकवचनान्तं भवति इदम् इति शब्दस्य। तृतीयं पदं भवति भुक्तं, भुक्तम् इति प्रथमान्तं भवति, यस्य च श्राद्धम् इत्यत्र अन्वयः वर्तते। समीचीनं। ततः भुक्तमिति प्रथमान्तात् इत्युक्तम् इनिठनौ इति अस्ति अग्रे। इनिश्च ठन्श्च इनिठनौ एवं रीत्या तृतीयम् इदं पदं भवति, इतरेतरयोगद्वन्द्वसमासः च अत्र भवति। सम्यक्। ततः तत्र अग्रे उच्यते, नाम सूत्रस्य अर्थः उच्यते। प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते अधिकाराः अनुवर्तन्ते। सूत्रस्य अर्थः व्याख्यात्रा उच्यमानः अस्ति। किं कथयति पश्यन्तु। प्रथमान्तात् श्राद्धशब्दात्, नाम श्राद्धशब्दः अपेक्षितः, स च कीदृशः अपेक्षितः, प्रथमान्तः अपेक्षितः। अतः तस्मात् भुक्तम् अनेन इत्यर्थे इनिठनौ एतौ वा स्तः, एतौ वा इत्यर्थः, नाम इनिठनौ इत्येतौ विकल्पेन भवतः इति भावः। समीचीनं। श्राद्धमिति नपुंसकलिङ्गे अत्र प्रयुक्तं वर्तते। कथयति श्राद्धसाधनद्रव्ये श्राद्धशब्दो लाक्षणिकः इति। श्राद्धं कथं भोक्तुं शक्यते? श्राद्धस्य भक्षणं सम्भवति वा? न खलु। तर्हि अत्र कोऽर्थः श्राद्धस्य इत्येतत् श्राद्धसाधनद्रव्ये, नाम श्राद्धसाधनद्रव्यं यद्वर्तते तादृशे अर्थे श्राद्धशब्दः लाक्षणिकः, नाम लक्षणया प्रयुज्यते। नाम श्राद्धे निर्मितं यत् खाद्यं तादृशशब्दार्थे अपि, नाम तस्य अर्थे अपि श्राद्धशब्दः लक्षणया प्रयुज्यते इति भावः। सम्यक्। ततः अग्रे कथयति इनि प्रत्यये नकारात् इकारः उच्चारणार्थः इति। नाम इनि प्रत्ययः यः भवति, इनिठनौ प्रत्ययद्वयं खलु एतेन विहितं, तत्र नकारात् परतः यः इकारः अस्ति सः उच्चारणार्थकः वर्तते, तस्य अन्यत् प्रयोजनं नास्ति, तस्य इन् इति अवशिष्यते। समीचीनम्। अतः श्राद्धम् अनेन भुक्तम् इति विग्रहः भवति। श्राद्धशब्दात् इनि प्रत्ययः, श्राद्ध
इन् इति भवति। समीचीनं। श्राद्ध इन् इत्यवस्थायां सुप्रत्ययः भवति श्राद्धिन् सु। सौ चैतन्येन उपधः दीर्घः भवति श्राद्धीन् सु। हल्ङ्यादिना सोर्लोपः भवति न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति श्राद्धी इति अवशिष्यते। श्राद्धी इति रूपं तत्र पुंलिङ्गे अवशिष्यते। स्त्रीलिङ्गे श्राद्धिनी इति स्यात्, श्राद्धिनी इति स्यात्, नपुंसकलिङ्गे तु श्राद्धि इति। सम्यक्। इति तु इनि प्रत्ययस्य पक्षे। अधुना धनः पक्षे अपि रूपं तत्र मूले दत्तं यद् वर्तते तदपि साधनीयं, तदपि द्रष्टव्यं। तदेव श्राद्धं भुक्तम् अनेन इत्यस्मिन्नेव विग्रहे, नाम विग्रहः समानः। श्राद्ध इत्यस्मात् शब्दात् ठक् इति ठन् इति प्रत्ययः भवति। सम्यक्। ठनः ठ अवशिष्यते, तस्य ठस्येकः इत्यनेन सूत्रेण इकादेशः भवति। श्राद्ध इक मेलनेन श्राद्धिक सुप्रत्ययः तस्य ऋत्विसर्गे सति श्राद्धिकः इति प्रयोगः तत्र सिद्धः भवति। समीचीनं। ततः अस्मिन् सूत्रे तु एतावानेव विशेषः भवति। इदानीम् अग्रिमं सूत्रं वयम् अत्र पश्यामः। अग्रे च सूत्रं वर्तते पूर्वादिनिः इति। तत्र पूर्वादिनिः इत्यत्र पूर्वात् इति प्रथमं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। इनिः इति प्रथमान्तं भवति। पूर्वात् इति पञ्चम्यन्तम्, इनिः इति प्रथमान्तं भवति। प्रकृते श्राद्धमनेन भुक्तमिनिठिनौ इत्यस्मात् सूत्रात् अनेन इति अनुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् इत्यस्मात् तत्र नाम अस्य सूत्रस्य अत्र अधिकारः एव भवति। समर्थानां प्रथमाद्वा। समीचीनम्। अपि च तद्धिताः इत्येतस्य अधिकाराः अत्र अन्तर्भवन्त्येव। समीचीनं। ततः प्रकृते अस्य सूत्रस्य अर्थः द्रष्टव्यः वर्तते। समीचीनं। तत्र व्याख्याता कथयति अनेन इति कर्तृतृतीयान्तम् अनुवर्तते, नाम तस्य अनुवर्तनं भवति इति तु अस्माभिः दृष्टमेव। अग्रे कथयति काङ्क्रियां प्रति कर्ता इत्याकाङ्क्षायां भुक्तं पीतम् इत्यादि, नाम अनेन भुक्तम् अनेन पीतम् इत्यादि या कापि क्रिया तत्र अध्याहर्तुं शक्या। तदेव इत्यादि यत्किञ्चित् क्रियापदम् अध्याहार्यं, नाम या कापि क्रिया अत्र अध्याहर्तुं शक्या इति भावः। समीचीनं। कथयति उपस्थितत्वात् क्रियार्थभूतं क्रियासामान्यमेव प्रतीयते। एवं खलु, नाम क्रियधातोः यः अर्थः तदर्थभूतं क्रियासामान्यमेव अत्र प्रतीयते इति भावः। ततश्च सूत्रार्थं कथयन्नस्ति अग्रे, नाम तत्र पूर्वादिनिः इत्यस्य सूत्रार्थः कथं सम्भवति इति चेत् तद् कथयति। ततश्च पूर्वं कृतम् अनेन इति विग्रहे, पूर्वं कृतम् अनेन इति विग्रहे कृतम् इत्यादि विक्रया कृतं, पुनः पठामि। ततश्च पूर्वं कृतम् अनेन इति विग्रहे कृतम् इत्यादि क्रियाविशेषणात् पूर्वशब्दात् अनेन इत्यर्थे इनिः स्यात् इत्यर्थः। कृतम् अनेन इत्यस्मिन् अर्थे इनि प्रत्ययः भवति इति भावः। एवं खलु। कृतम् इत्यादि क्रियाविशेषणत्वेन प्रयुज्यते कः पूर्वशब्दः इति भावः। तस्मात् पूर्वशब्दात् अनेन इत्यस्मिन् अर्थे इनि प्रत्ययो भवति इत्यर्थः। समीचीनं। ततः तत्र उदाहरणं साध्यते। पूर्वं कृतम् अनेन पूर्वी इति। समीचीनं। यः कश्चन वर्तते तेन यत्किमपि कार्यं पूर्वं कृतं वर्तते, अतः सः पूर्वी इत्युच्यते।
सम्यक्। ततः तत्र आम् उदाहरणमपि सिद्धम्। उदाहरणानन्तरम् उदाहरणं तत्र तदेव यथा श्राद्धि इत्यत्र विभक्तिकार्यं कृतं खलु तद्वत् पूर्वं कृतम् अनेन इति पूर्वी इत्यत्रापि विभक्तिकार्यं पूर्ववदेव कर्तव्यमिति भावः। पूर्वं कृतमनेन पूर्वी पूर्वशब्दात् इनि पूर्व इन् यस्य चैत्यनेन अकारलोपः पूर्विन् ततः सुप्रत्यये परतः पूर्वी न लोपे उदादीर्घे च सति पूर्वी इति रूपं सिद्धं भवति इति एतावान् विशेषः एव अस्मिन् सूत्रे भवति। अधुना अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवं सपूर्वाच्च इत्यस्ति अग्रिमं सूत्रं। सूत्रे द्वे पदे स्तः। सपूर्वात् इति एकं पदं भवति पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अपरं पदम् अव्ययपदं तत्र भवति। तत्र सपूर्वात् इत्यत्र विग्रहः ज्ञेयः। पूर्वेण सह सपूर्वम् एवं प्रकृते पूर्वादिनिः इति सूत्रमनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद् वा तद्धिताः इत्येते च अधिकाराः अत्र लभ्यन्ते। सूत्रार्थः उच्यते व्याख्यात्रा पश्यन्तु। विद्यमानपूर्वादपि पूर्वशब्दात् उक्तविषये इनिः स्यादित्यर्थः। नाम विद्यमानपूर्वादपि नाम यस्य पूर्वत्वेन किमपि पदं वर्तते तदेव कथयति अग्रे स्पष्टतार्थं पूर्वान्तादिति भावः। एवं खलु पूर्वं गतसूत्रेण पूर्वशब्दादेव इनि प्रत्ययः विहितः एतेन पूर्वान्तात् इनिः अधुना विधीयते। एवं खलु इतोपि विशेषः उदाहरणे ज्ञातः भविष्यति। अग्रे कथयति तत्र प्रातिपदिकविशेषणत्वे अपि प्रत्ययविधौ तदन्तविधिप्रतिषेधात् अप्राप्ते सूत्रमिदं। समीचीनं। नाम प्रातिपदिकविशेषणत्वे सति अपि अत्र प्रत्ययविधौ तदन्तविधिप्रतिषेधः नाम प्रत्ययविधौ तदन्तविधेः प्रतिषेधः उच्यते खलु। तत्र येन विधिस्तदन्तस्य इत्यत्र वार्तिकं पठितं खलु तेन निषेधः उच्यते। अतः परन्तु पूर्वान्तादपि भवतु प्रत्ययः एतदर्थं पृथक्तया इदं सूत्रमारब्धम् इति भावः। समीचीनं। केवलम् इदमेव सूत्रं यदि क्रियते स्म तर्हि केवलात् पूर्वशब्दात् इनिः न सिद्ध्यति स्म पूर्वी इति न सिद्ध्यति स्म। पूर्वान्तादपि भवतु इत्येतदर्थं तदन्तविधेः तदन्तविधेः बाधः च भवतु इत्येतदर्थम् इदं सूत्रम् अत्र आरब्धम् इति भावः। समीचीनम्। अग्रे कथयति कृतपूर्वीकटम् इति उदाहरणं। तर्हि कथं विग्रहः कथं प्रकृते इति चेत् तत्र कृतं पूर्वं कृतम् अनेन तत्र पूर्वं कृतम् अनेन इति विग्रहे पूर्वकृत इत्यस्मात् शब्दात् नैव कृतपूर्व इत्यस्मात् शब्दात् तत्र समासः भवति। कृतशब्दस्य पूर्वनिपातः भवति। कृतपूर्व नाम केवलसमासः अत्र उच्यते। सः सुपा इत्यनेन केवलसमासः उच्यते। कृतपूर्वशब्दः अत्र सिद्ध्यति। कृतपूर्वशब्दः इदानीं पूर्वान्तः अस्माकं सविधे लभ्यते। अतः सपूर्वाच्च नाम अस्य पूर्वत्वेन कृत इति शब्दः प्रयुक्तः वर्तते इति कृत्वा इनि प्रत्ययः भवति। कृतपूर्व इन् यस्य इत्यनेन अलोपः। कृतपूर्व इन् कृतपूर्विन् सुप्रत्ययः ततः तत्र
सोर्लोपः नकारस्य च लोपः भवति, उपधादीर्घः आदौ भवति, ततः सोर्लोपः नकारस्य च लोपः क्रमशः हल्यादिना अपि च नलोपः इत्यादिना च सूत्रेण कृतपूर्वी इति रूपं सिद्धं भवति। समीचीनं। कृतपूर्वी कटम् इति तत्र उदाह्रियते। कटम् इत्यत्र द्वितीया वर्तते। समीचीनं। तत्र कृतपूर्वी कटम् इत्यवस्थायां नाम अस्मिन् उदाहरणे कटम् इत्यत्र द्वितीया कुतः इत्यस्मिन् विषये तत्र विस्तरेण विमर्शः कर्तृकर्मणोः कृति इति सूत्रे उक्तः, अस्माभिः विस्तरेण च पठितः। तत्र कथयति, पश्यन्तु, व्याख्याता अपि कथयति, अत्र यद्वक्तव्यं तत् कर्तृकर्मणोः कृति इत्यत्र उक्तम् इति। तत्र च किम् उक्तं, तत्र वस्तुतः कर्तृकर्मणोः कृति इति किं कथयति, कृद्योगे कर्तरि कर्मणि च षष्ठी स्यात् इत्युच्यते। प्रकृते कृद्योगः नास्ति खलु, प्रकृते तु तद्धितप्रत्ययः वर्तते। आम्, पूर्वपदं यद् वर्तते अत्र कृतं, तत्र कृतप्रत्ययः वर्तते, परन्तु तन्न स्वीक्रियते। कृतपूर्वी इत्यत्र समग्रे पदे कः प्रत्ययः वर्तते तदत्र दृश्यते, अवलोक्यते। कृतपूर्वी इत्यत्र इनि इति तद्धितप्रत्ययः वर्तते, अतः तत्र यदि कर्तृकर्मणोः कृति इत्यत्र कर्तृ इति कृति इति नोच्येत, तर्हि कर्तृकर्मणोः इति एतावता सूत्रेण एव प्रकृते कटः इति यः कर्मभूतः वर्तते तत्रापि षष्ठी विभक्तिः स्यात्, कृतपूर्वी कटस्य इति स्यात्। अतः प्रत्युदाहरणत्वेन तत्र कर्तृकर्मणोः कृति इत्यत्र कृतपूर्वी कटम् इति उक्तं। तत्र च विस्तरेण अस्माभिः व्याख्यायाम् अत्र विमर्शः कृतः, भवन्तः स्मरेयुः। तत्र बहवः पूर्वपक्षाः, तेषाञ्च उत्तरपक्षत्वेन समाधानानि अस्माभिः पठितानि। तद् समासेन स्मारयन्नस्ति, नाम लाघवेन स्मारयन्नस्ति, तावदेव। अत्र यद् वक्तव्यं तत् कर्तृकर्मणोः कृति इत्यत्र एव उक्तं, नाम कटम् इति द्वितीया कर्मणि एव वर्तते इति भावः। समीचीनं। ततश्च आम्, अस्मिन् सूत्रे एतावानेव विशेषः भवति। इदानीम् अग्रिमं सूत्रं वयम् अत्र पठामः। अग्रे सूत्रं भवति इष्टादिभ्यश्च इति। तत्र सूत्रे द्वे पदे भवतः इष्टादिभ्यः इति एकं, पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति, च इति अव्ययपदं भवति। समीचीनं। तत्र विग्रहः उच्यते इष्टादिभ्यः इत्यस्य एवमुच्यते, आदिः नाम इष्टम् आदिः येषां ते इष्टादयः तेभ्यः इष्टादिभ्यः इत्येवं रीत्या विग्रहः क्रियते। समीचीनं। च इति अव्ययपदं भवति इत्युक्तमेव। पूर्वादिनिः इत्यस्मात् सूत्रात् इनिः इत्यनुवर्तते, ततः श्राद्धमनेन भुक्तं निठनौ इत्यस्मात् सूत्रात् अनेन इति अनुवर्तते, ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा तद्धिताः इत्येते अन्ये च अधिकाराः अत्र लभ्यन्ते, अनुवर्तन्ते इति भावः। समीचीनं। व्याख्याता सूत्रार्थं कथयति, किं कथयति, इष्टादिभ्यः तृतीयान्तेभ्यः अनेन इत्यर्थे इनिः स्यादित्यर्थः। समीचीनं। तत्र उदाहरणे प्रवेशात् पूर्वम् इष्टादिगणे के शब्दाः सन्ति पठिताः तान् एकवारं पश्यामः। तत्र इष्ट, पूर्त, उपासादित, निगदित, परिगदित, परिवादित, निकथित, निषादित, निपठित, संकलित, परिकलित, संरक्षित, परिरक्षित, अर्चित, गणित, अवकीर्ण, आयुक्त, गृहीत, आम्रात, श्रुत, अधीत, अवधान, आसेवित, अवधारित, अवकल्पित, निराकृत, उपकृत, उपाकृत, अनुयुक्त, अनुगणित, अनुपठित, व्याकुलित
इति प्रायशः क्तप्रत्ययान्ताः शब्दाः आधिक्येन अत्र दृश्यन्ते। क्तप्रत्ययान्तभिन्नाः अपि वर्तन्ते। अस्तु, एवं तर्हि उदाह्रियते। मूले पश्यन्तु, इष्टम् अनेन इति। इष्टम् अनेन इष्टी। नाम येन इष्टं सः इष्टी भवति। इष्टं नाम यज्ञः येन कृतः, सः इष्टी भवति। तर्हि इष्टम् अनेन इति इत्यस्मिन् विग्रहे इष्ट इत्यस्मात् शब्दात् इनि प्रत्ययः भवति, इष्टादिभ्यश्च इत्यनेन। समीचीनम्। अतः तत्र इनि प्रत्यये सति इष्ट इन् यस्य चैतन्येन अकारलोपः इष्टिन् इति रूपं सिद्धं भवति। पूर्ववदेव अत्रापि तदेव सोर्लोपः उपधः दीर्घः सोर्लोपः नकारस्य च लोपः नाम विभक्तिकार्यं कृत्वा इष्टी इति रूपं सिद्धं भवति, इति रूपं लभ्यते। समीचीनं। ततः तत्र अग्रिमं तत्र उदाहरणम् इतोपि एकं प्रदत्तं वर्तते, वयं पश्यन्तः स्मः। अधीति इति इत्यस्ति अग्रे उदाहरणं। तर्हि कथं विग्रहः? अधीतम् अनेन इति अधीति। पूर्वदेव इनि प्रत्ययः विभक्तिकार्यं कृत्वा अधीति इति रूपं सिद्धं भवति। अधीतम् अनेन। समीचीनम्। इति विग्रहः भवति। अधीति व्याकरणे इति एतादृशाः प्रयोगाः अपि तत्र कारकेषु अस्माभिः पठिताः खलु। समीचीनम्। अस्तु, अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रम् अधुना प्रविशामः। अग्रे सूत्रं वर्तते छन्दसि परिपन्थि पुनः वदामि, छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरि इत्यस्ति। सम्यक्। सूत्रस्य पदच्छेदः आदौ अस्ति द्रष्टव्यः। सूत्रे तत्र प्रथमं पदं भवति छन्दसि। छन्दसि इति शब्दस्य पञ्चमी विभक्तेः एकवचनान्त, सप्तमी विभक्तेः एकवचनान्तं भवति। ततः परिपन्थि परिपरिणौ इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति। ततः पर्यवस्थातरि इति तत्र तृतीयं पदं भवति। पर्यवस्थातृ इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तञ्च इदं रूपं भवति। सम्यक्। ततः तत्र किं किम् अनुवर्तते इति चेत्, पूर्वादिनिः इत्यस्मात् सूत्रात् इनिः इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा तद्धिताः इति एते अधिकाराः च अत्र अनुवर्तन्ते। व्याख्यातारं पश्यामः। किं कथयति? परिपन्थिन् परिपरिन् एतौ शब्दौ छन्दसि निपात्येते पर्यवस्थातरिवाच्ये इति। पर्यवस्थाता अर्थात् मार्गस्य अवरोधकः, लुण्ठाकः, सः अत्र विवक्षितः वर्तते। समीचीनम्। तत्र अयं नाम अत्र शब्दद्वयं निपात्यते इति भावः। परिपन्थिन् परिपरिण् इति कथयति, अग्रे कथयति। पर्यवस्थातृशब्दात् इनि प्रत्यये, कः शब्दः? मूलशब्दः अत्र पर्यवस्थातृशब्दः ऋकारान्तः भवति। तस्मात् इनि प्रत्ययः विधीयते। इनि प्रत्यये अवस्थातृशब्दस्य पन्थादेशः परिपन्थिन् शब्दः, नाम पन्थादेशे, नाम अवस्थातृ इति मूलशब्दः यः भवति तस्य स्थाने पन्थ इति आदेशः क्रियते, आदेशः निपात्यते। सम्यक्। तर्हि परि
अवस्थातृ इत्यस्य स्थाने तु पन्थ इति जातः, परिपन्थ इनि यस्य चैतन्येन अलोपे सति परिपन्थिन् इति शब्दः सिद्धः भवति। समीचीनम्। अग्रे कथयति पर्यवस्थातृ शब्दात् इनि प्रत्यये अवस्थतृ अवस्थातृ इति वक्तव्यम्। अवस्थतृ इति न अवस्थातृ। समीचीनम्। अवस्थातृ शब्दस्य पर इत्यादेशे परिपन्थिन् शब्दः नाम पर्यवस्थातृ शब्दः भवति। अवस्थातृ शब्दस्य स्थाने पर इति आदेशः का स्थितिः जाता? परि पर इन् अर्थात् इन् अर्थात् इनि इनि इत्यस्य इन् अवशिष्यते इति भावः। सम्यक्। तर्हि परिपर इन् यस्य चैतन्येन रेफोत्तरवर्तिनः अकारस्य लोपः भवति। परिपर् इन् परिपरिन्। सम्यक्। परिपरिन् शब्दः सिद्धः भवति। तर्हि रूपद्वयमत्र सिद्धं भवति। परिपन्थी परिपरी इति तस्य बहुवचने परिपन्थिन् इत्यस्य परिपन्थिनः इति बहुवचने भवति। परिपरिन् इत्यस्य बहुवचने परिपरिणः इति प्रयोगः भवति इति भावः। परिपन्थी अर्थात् सम्पन्नः अथवा बलवान् कश्चन। परिपरी इत्यस्यापि स एव अर्थः। समीचीनम्। तत्र उदाहरति किं कथयति? मा त्वा विदन् परिपन्थिनः मा वा परिपरिणो विदन् इति श्रुतौ उदाहरणम्। अग्रे च कथयति इदं सूत्रं प्रक्रियायामेव व्याख्यातुम् उचितं। वैदिकप्रक्रियायामेव व्याख्यातुम् उचितं। नाम छन्दसि खलु उक्तं, तर्हि कुतः अत्र इदं सूत्रमानीय व्याख्येयं? तत्रैव खलु व्याख्यातुं शक्यते, अत्र कुतः व्याख्यायते? मूले कथयति लोके तु परिपन्थिशब्दः न न्याय्यः। नाम लोके परिपन्थिशब्दः न प्रयुज्यते। तर्हि अत्र इदं सूत्रं कुतः व्याख्यातम्? इदं सूत्रं वैदिकप्रकरणे एव खलु व्याख्यातव्यम्। अतः अत्र अस्य एतावदेव कथनाय नाम लोके परिपन्थिन् शब्दः न न्याय्यः इति कथनाय लौकिकप्रकरणे इदं सूत्रं व्याख्येयम् इति तु न युज्यते। छन्दस्सम्बद्धम् इदं सूत्रम्। अतः छन्दसः प्रकरणे अर्थात् वैदिकप्रकरणे वैदिकप्रक्रियायामेव इदं सूत्रमपि तत्र व्याख्यातव्यम् इति व्याख्यातुः कथनं। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे अत्र सूत्रं भवति अनुपद्यन्वेष्टा इति। समीचीनम्। सूत्रस्य पदच्छेदः आदौ अस्माभिः वर्तते द्रष्टव्यः। अनुपदी इति प्रथमान्तं पदं भवति। प्रथमाविभक्तेः एकवचनान्तं पदं भवति। समीचीनम्। अन्वेष्टा इत्यपि प्रथमान्तं भवति। अनुपदी इति अनुपदिन् इति शब्दस्य प्रथमान्तं भवति। अन्वेष्टा इत्यपि प्रथमान्तं पदं भवति। प्रकृते पूर्वादिनिः इत्यस्मात् सूत्रात् इनिः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा तद्धिताः इत्येते च अधिकाराः अनुवर्तन्ते। समीचीनम्। तत्र व्याख्याता कथयति पदस्य पश्चात् अनुपदम्। सम्यक्। पश्चादर्थे अव्ययीभावः भवति। एवं खलु अव्ययं विभक्ति समीपे समृद्धि वृद्धिर्था पश्चात् यथा तेन सूत्रेण इत्यादिना सूत्रेण अव्ययीभावः भवति। अनुपदमिति सिद्ध्यति। कथयति सप्तम्याः अम्भावः। सप्तम्याम् अपि तत्र नाव्ययीभावः ततों तु पञ्चम्याः इत्यनेन अम्भावो भवति इति भावः। समीचीनं। सप्तमी वस्तुतः अत्र वर्तते इति भावः। अग्रे कथयति अनुपदम् इत्यस्मात् अन्वेष्टरि अर्थे। अनुपद इत्यस्मात् शब्दात् अन्वेष्टरि अन्वेष्टा अन्वेषणं करोति यः सः अन्वेष्टा अन्वेष्टरि अर्थे इनि प्रत्ययः निपात्यते। इनि इति प्रत्ययः यः अस्ति तस्य निपातनं क्रियते इति भावः।
सम्यक् तत्र उदाहृतं मूले पश्यन्तु अनुपदम् अन्वेष्टा गवाम् अनुपदी इति एवं खलु नाम गवाम् अनु गाः अनु यः प्रचलति तादृश गवान् चारकः सः अनुपदी इति भवति अनुपदिन् इति नाम निपात्यते अनुपदिन् इत्यस्मात् सुप्रत्ययः भवति अन्या सर्वापि प्रक्रिया पूर्ववदेव भवति नाम उपधः दीर्घः सोर्लोपः नस्य च लोपः अनुपदी इति रूपं तत्र लभ्यते इदं सिद्धमेव निपातितं सूत्रे अस्मिन् अर्थविशेषे एतावान् विशेषः अस्मिन् सूत्रे भवति इदानीं वयम् अग्रिमं सूत्रम् अत्र पश्यामः अग्रे च सूत्रं वर्तते एवं साक्षात् द्रष्टरिसंज्ञायाम् इत्यस्ति सम्यक् तत्र सूत्रे प्रथमं पदं भवति साक्षात् इति अव्ययं भवति लुप्तपञ्चमीकम् अव्ययं भवति द्रष्टरि इति द्रष्टृ इति ऋकारान्तस्य शब्दस्य पुल्लिङ्गे सप्तमीविभक्तेः एकवचने भवति प्रयोगः द्रष्टरि समीचीनं ततः संज्ञायाम् इति संज्ञा इत्यस्य शब्दस्य सप्तमीविभक्तेः एकवचने भवति रूपम् समीचीनं प्रकृते पूर्वादिनिः इत्यस्मात् सूत्रात् इनिः इत्यनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वात् तद्धिताः इत्येते च अधिकाराः अत्र लभ्यन्ते समीचीनम् अग्रे कथयति व्याख्याता कथयति साक्षात् इति अव्ययम् इत्युक्तमेव इह शब्दस्वरूपपरं लुप्तपञ्चमीकं नाम तत्र साक्षात् इति अव्ययं भवति तत्र पञ्चमी विभक्तिः यद्यपि विवक्षिता वर्तते परन्तु पञ्चम्याः अत्र लुक् अस्ति शब्दस्वरूपपरम् इदं भवति अस्य शब्दस्य स्वरूपमेव एतादृशं वर्तते परन्तु अत्र तद् अव्ययम् अपि अत्र पञ्चम्यन्ततया निर्दिष्टं वर्तते इति भावः सम्यक् अव्ययीभावसमासनिष्पन्नं यदि इदं नाम साक्षात् अक्षिणा सह इति किमपि अर्थं परिकल्प्य तर्हि अपि अत्र तदेव विभक्तिकल्पना क्रियते नाम पञ्चमी विभक्तिः अत्र वर्तते विभक्तेः लुक् च अत्र वर्तते कथयति अग्रे सूत्रार्थं कथयति साक्षात् इति अव्ययात् द्रष्टर्यर्थे इनिः स्यात् इति भावः नाम द्रष्टा इत्यस्मिन् अर्थे इनि इति प्रत्ययो भवति इति भावः समीचीनं तत्र उदाह्रियते साक्षी साक्षात् द्रष्टा साक्षी इत्युक्तं खलु तर्हि साक्षात् इत्यवस्थायां ततः इनि प्रत्ययः भवति साक्षात् इनि इत्यस्य इन् अवशेषते साक्षात् इन् इति स्थितिः भवति अग्रे व्याख्याता कथयति यः कर्मणि स्वयं न व्याप्रियते किन्तु कर्म क्रियमाणं पश्यति स्वयं साक्षी इत्युच्यते नाम स्वयं तु कर्म न करोति परन्तु यः कर्म कुर्वन् वर्तते नैव परन्तु क्रियमाणं यत् कर्म वर्तते तत् कर्म यः पश्यति सः साक्षी भवति तर्हि का स्थितिः आसीत् साक्षात् इन् तत्र कथयति अग्रे साक्षात् इति अव्ययात् इनि प्रत्ययः विहितः अग्रे अव्ययानां भमात्रे इति टिलोपः अव्ययानां भमात्रे टिलोपः वक्तव्यः इति पूर्वं पठितं खलु अतः तेन साक्षात् इत्यत्र टिभागः कः आत् तस्य लोपः भवति साक्ष इन् मेलनेन साक्षिन् सुप्रत्ययः उपधः दीर्घः सोर्लोपः नकारस्य च लोपः साक्षी इति रूपं तत्र सिद्ध्यति विभक्तिकार्यं विधाय समीचीनम् इति एतावान् विशेषः साक्षात् द्रष्टृसंज्ञायाम् इत्यस्मिन् सूत्रे
तत्र भवति। समीचीनम्। इदानीम् अग्रिमं सूत्रम् अत्र पठामः। अग्रिमं सूत्रं वर्तते एवं। क्षेत्रियच् क्षन्तव्यः, पुनः वदामि, क्षेत्रियच परक्षेत्रे चिकित्स्यः। सूत्रे प्रथमं पदं भवति क्षेत्रियच्। समीचीनम्। इदं प्रथमान्तं भवति। परक्षेत्रे, परक्षेत्रे इत्यपि प्रथमान्तं भवति। चिकित्स्यः, चिकित्स्यः इत्यपि प्रथमान्तमेव भवति। परस्य क्षेत्रं परक्षेत्रं। क्षेत्रमत्र शरीरवाचकं, नाम शरीरार्थे क्षेत्रशब्दः अत्र प्रयुक्तः वर्तते। षष्ठीतत्पुरुषः भवति। परस्य क्षेत्रं परक्षेत्रं परक्षेत्रे। तत्र व्याख्याता कथयति, परम् अन्यत् क्षेत्रं, परम् अर्थात् अन्यत्, अपरम् एतन्न, अन्यत्, अन्यत् क्षेत्रं शरीरं, क्षेत्रम् अर्थात् शरीरम् इत्यर्थः, तद् परक्षेत्रं भवति। नाम अन्यत् शरीरं यद् भवति तत् परक्षेत्रम् इत्युच्यते। चिकित्स्यः अर्थात् प्रतिकार्यः। समीचीनम्। चिकित्स्यः नाम प्रतिकार्यः, तस्य चिकित्सा कर्तव्या इति भावः। ततः कथयति, कितेर्व्याधिप्रतिकारे इत्युक्तेः। चिकित्सा नाम यस्य प्रतिकारः कर्तव्यः, यस्य चिकित्सा कर्तव्या, नाम प्रतिकारः नाम तस्य अपायः, तस्य अपगमनं, तस्य निवृत्तिः। तत्र कोशवाक्यं वा अथवा क्वथ्यं वाक्यमिदम् उक्तं, कितेर्व्याधिप्रतिकारे प्रतीकारे इत्युक्तं। तत्र दीर्घ ईकारः दृश्यते, पूर्वं तु ह्रस्व इकारः उच्यमानः वर्तते एतेन, चिकित्स्यः अर्थात् प्रतिकार्यः इति। अस्तु, सूत्रार्थं पश्यामः। कथयति, परक्षेत्रशब्दात् सप्तम्यन्तात्, कः शब्दः? परक्षेत्र इति सप्तम्यन्तात् चिकित्स्यः इत्यर्थे घच्, कः प्रत्ययः? घच्। एवं किल, परशब्दस्य लोपश्च निपात्यते। नाम घच् प्रत्ययः पर इति शब्दः यः अस्ति तस्य च लोपः निपात्यते। एवं खलु? तर्हि कः मूलशब्दः? परक्षेत्रशब्दः। तस्मात् कः प्रत्ययः? घच् प्रत्ययः। घचः घ अवशिष्यते, तस्य घकारस्य इ आदेशः भवति। इय अ, परक्षेत्र इय। तदनन्तरम् एतेनैव सूत्रेण पर इत्यस्य लोपः अपि निपात्यते खलु। अतः क्षेत्र इय, यस्य चेत्यनेन अकारलोपः, क्षेत्रि इय, क्षेत्रिय। समीचीनं। क्षेत्रीय इति शब्दः अत्र एवं रीति, नाम तस्मिन् शब्दे इदमिदं निपात्यते। चित्करणं तु स्वरार्थं, क्षेत्रियच् इति, तस्य तु इति संज्ञा भवति, लोपः भवति इति भावः। समीचीनम्। तत्र क्षेत्रियो व्याधिः इति उक्तं खलु मूले। तत्र अग्रे उक्तं, शरीरान्तरे चिकित्स्यः अप्रतिकार्यः इत्यर्थः इति। एवं खलु? तत्र कथयति व्याख्याता, शरीरान्तरे अर्थात् भाविनि शरीरे चिकित्स्यः, न तु वर्तमाने शरीरे इत्यर्थः। नाम तादृशः व्याधिः यस्य अस्मिन् शरीरे, वर्तमानशरीरे चिकित्सैव नास्ति, मरणमेव उपायः। फलितमाह अप्रतिकार्यम् इति, नाम अप्रतिकार्यः इति, नाम यस्य चिकित्सा एव न सम्भवति, यस्य अस्मिन् शरीरे चिकित्सा न सम्भवति, भावी शरीरे एव चिकित्सा भविष्यति, अस्य शरीरस्य तु नाशः भविष्यत्येव एतेन रोगेण, एतेन व्याधिना। अतः तादृशः अयं व्याधिः क्षेत्रीयः व्याधिः इत्युच्यते इति भावः। समीचीनम्। अद्यतनपाठे तावत् एतावदेव पठामः। मुनित्रयं नमस्कृत्य, उक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु मत्वर्थीयप्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।